तर्हि सुशील भवती वक्रतुण्डमहाकाय श्लोकं वदति वा? वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सम्यक्। सरयु पठामि संस्कृतं नित्यं। भवती वदतु, भवत्याः माता अनुवदति, अस्तु वा? पठामि संस्कृतं नित्यं पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। सम्यक्। इदानीं किं कुर्मः? इदानीं तु आरम्भे एकः एव श्लोकः भवतु इति आसीत्। अत्र श्लोकचतुष्टयम् अस्ति। पठामि संस्कृतं नित्यमिति प्रथमः श्लोकः। तथा इतोपि अन्ये त्रयः श्लोकाः सन्ति। अहं तान् श्लोकान् अहम् अद्य कृपया अहं वदामि, भवन्तः अनुवदन्तु। मम ध्वनिः सम्यक् नास्ति, भवन्तः जानन्ति, परन्तु यथा संस्कृतम् उच्चारणं कथं भवतु तद् जानन्तु, अनन्तरं भवन्तः गृहे अभ्यासं कुर्वन्तु, अस्तु वा? अहं द्विवारं वदामि, भवन्तः प्रथमवारं केवलं शृण्वन्तु, द्वितीयवारं मया सह वदन्तु, अस्तु वा? सो द्विवारं वदामि, प्रथमवारं शृण्वन्तु, द्वितीयवारं मया सह अनुवदन्तु। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्, नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो, संस्कृतस्य सदा भक्तो, वन्दे संस्कृतमातरम्, वन्दे संस्कृतमातरम्। सम्यक्। इदानीं अहं केवलम् अहं वदामि, भवन्तः अनुवदन्तु। अहं न वदामि, अस्तु वा? सो अहं वदामि, भवन्तः अनुवदन्तु। तृतीयश्लोकः। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये, आत्मानमाहुतं मन्ये, आत्मानं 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 आहुतं मन्ये, आहुतं मन्ये, हाँ, आत्मानं आहुतं, आत्मानमाहुतं, आत्मानमाहुतं मन्ये, आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरम्, वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च, हिन्दुधर्मं समाजं च, पवित्रां संस्कृतिं तथा, पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम, संरक्ष्य ननुकुर्याम। अहं तु संरक्ष्य इति भवन्तः सम्यक् शृण्वन्तु इति तथा कृतवान्। यदा श्लोकं वदामः, संरक्ष्य ननुकुर्याम, संरक्ष्य ननुकुर्याम। विश्वं शान्तिसमन्वितम्, विश्वं शान्तिसमन्वितम्। सम्यक्, उत्तमम्। इदानीं श्रीकर, अनन्तरं शीर्षः। एक वीडियो आन् कुरुतां। शीर्षः श्रीकर, वीडियो आन्। सम्यक्, उत्तमम्। टिपिकल् टीनेजर् इव आचरति सः श्रीकरः।
सम्यक् इदानीं तत्र इष्टदेवता प्रार्थना ಶ್ರೀಕರ ಕೇಳಿಸುತ್ತನಾ? ಕೇಳಿಸುತ್ತೆ. ಓಕೆ, ಇವಾಗ ಇಷ್ಟದೇವತಾ ಪ್ರಾರ್ಥನಾ. ಶೀರ್ಷ ನೀನು ಹೇಳು, ನಿಂಗೆ ಯಾವ ಇಷ್ಟದೇವತಾ ಶ್ಲೋಕ ಬರುತ್ತೆ ನೀನು ಹೇಳ್ಬೇಕು. ಶ್ರೀಕರ ಅದನ್ನ ಶ್ರೀಶ ಇಲ್ಲ, ನಾನು ಒಬ್ನೇ. ಅದಿದ್ನಲ್ಲ ಅಲ್ಲಿ ನೋಡಿದ್ರೆ ನೋಡಾಯ್ತು ನಾವು. ಶ್ರೀಶ ಬಾರ ಬರಲ್ಲ ಅಂತವನು. ಬರ್ಬೇಕು ಅಂತ ಹೇಳು. ಬರ್ಬೇಕಂತೆ. ಬಾರ ಬರ್ತಾ ಇದ್ರೆ ಚಾಕ್ಲೇಟ್ ಸಿಗಲ್ಲ ಅಂತ ಹೇಳು ಜುಲೈನಲ್ಲಿ. ಬರಲ್ವಂತೆ. ಹಾಗಾದ್ರೆ ಚಾಕ್ಲೇಟ್ ಬೇಡವಾ ಜುಲೈನಲ್ಲಿ ಕೇಳು. ಜುಲೈಲಿ ಚಾಕ್ಲೇಟ್ ಬೇಡವಾ ಕೇಳು. ನಾನೇ ಹೇಳ್ತೀನಿ. ಓಕೆ, ಬೇಡ. ಶ್ರೀವತ್ಸ ಶ್ರೀಹರ್ಷ. ಓಕೆ, ಶ್ರೀವತ್ಸ ಇಷ್ಟದೇವತಾ ಪ್ರಾರ್ಥನಾ ವದತಿ ಶ್ರೀಹರ್ಷ ಅನುವದತಿ. ವಸುದೇವಂ ಸುತಂ ದೇವಂ ಕಂಸಚಾಣೂರಮರ್ದನಂ ದೇವಕೀ ಪರಮಾನಂದಂ ಕೃಷ್ಣಂ ವಂದೇ ಜಗದ್ಗುರು. सम्यक्. So ಶ್ರೀವತ್ಸ ಪುನಃ ವದತು. ರಮ್ಯಾ भवत्याः पतिः यत् वदति शृणोतु, अनन्तरं किम् इति वदतु, अस्तु वा? एषः एव श्लोकः. वदतु. ವಸುದೇವಸುತಂ ದೇವಂ. ಈ ಕರೆಕ್ಟ್ ಮಾಡ್ಕೊಂಬಿಟ್ಟ ಹುಡುಗ. ವಸುದೇವ ಸುತಂ ಒಂದೇ ಪದ. ನೀನು ವಸುದೇವಂ ಅಂತ ಹೇಳಿದೆ. ವಸುದೇವಂ ಅಂದ್ರೆ ಅಪ್ಪನ ಹೆಸರಾಗೋಯ್ತು. ವಸುದೇವ ಸುತಂ इति एकमेव पदं. वसुदेवम् इति वदति तर्हि तद् पृथक् अभवत्. तेन वसुदेवः इति वसुदेवं तम् इति भवति. सुतम् इति तद् भिन्नं. तत्र किं वक्तव्यं? वसुदेवस्य सुतम् इति वक्तव्यं तत्र. परन्तु वसुदेवस्य इति स्या इति नूतनम् अक्षरं तत्र आगच्छति, छन्दः गच्छति. वसुदेवसुतम् इति वक्तव्यम्, अस्तु वा? सो समस्तपदं भवति. समस्तेन एव तत् पदं वक्तव्यं, तस्य उच्चारणं भवतु, अस्तु वा? सम्यक्. सो श्रीहर्ष वसुदेवसुतम् इति एकमेव पदं. वसुदेवं सुतम् इति नास्ति. सो इदानीम् उदाहरणं सत्यनारायणसुतः इति एकं पदं. श्रीहर्षः सत्यनारायणसुतः इति. तत्र भवान् श्रीहर्षः सत्यनारायणः सुतः इति वदति, गड्बड् भवति तत्र, अस्तु वा? तेन किं भवति? श्रीहर्ष दि सत्यनारायण द सन् इति भवति. तद् नास्ति. भवान् अस्ति सत्यनारायणस्य पुत्रः. समस्तपदं कुर्मः सत्यनारायणपुत्रः इति भवति. अवगतम्? उत्तमं. तर्हि वयम् अग्रे सरामः. शीघ्रं तत्र एकैकं वाक्यं वदामः यत् वयं जानीमः. तत्र विषयः कः भवतु इत्युक्ते इदानीं तत्र किं वदामः? किं वदामः? कः विषयः भवतु? अहं विस्मृतवान्. हनुमान् जयन्ती. हनुमान् जयन्ती, अस्तु. हनुमतः विषये वदामः. अस्तु, सम्यक्. ಅವನ ಹೆಸನ ಶೆಟ್ಟಿ ಹೇಳಿ ಹುಡುಗ ಶೀರ್ಷ. ಆಂಜನೇಯ ವಿಷಯದಲ್ಲಿದೆ ಶೀರ್ಷ ಇರ್ಬೇಕು ನಿನ್ ಕ್ಲಾಸಲ್ಲಿ. ಎಲ್ರು ಶೆಟ್ಟಿ ಹೇಳಿಗೆ ಹೋಗಿದಾರೆ, ಇಲ್ಲಿ ಬನ್ನಿ ಅಂತ. ಹೌದಾ? ಹೌದು. ಇವನಾಕ್ ಹೋಗಿಲ್ಲ? ರಥೋತ್ಸವ ಅಲ್ಲ, ಇವನಾಕ್ ಹೋಗಿಲ್ಲ? ಗೊತ್ತಿಲ್ಲ, ಕ್ಲಾಸ್ ಏನೋ.
अस्तु एकैकवाक्यं वदामः कः वदति आरम्भं करोति कः आरम्भं करोति अंजनस्य पुत्रः आंजनेयः हाँ पुनः वदतु अंजनाय सः वदतु ओके अंजनाय पुत्रः आंजनेयः अंजना इति सीता सीतायाः पुत्रः लवः अंजना अंजनायाः पुत्रः आंजनेयः अस्तु वा सम्यक् उत्तमं सो इदानीं तथा स्वीकुर्मः इदानीं तु कथारूपेण वदामः अस्तु वा अंजना सो अंजना इति अस्ति पुत्रः जातः आंजनेयः इति नाम अनन्तरं किं शिवत्स इदानीं तु बाल्यकालः बाल्यकालः आञ्जनेयः एकं वारं सूर्यसमीपे गतवान् एकवारं सः सूर्यं फलम् इति चिन्तयित्वा ग्रहीतुं ग्रहीतुम् उड्डयते नगीताने उड्डयते हार्ताने हारुವುದು उड्डयते सो तत्र सरयो उड्डयते इति क्रियापदम् अस्तु वा इदानीं आञ्जनेयः इति भिन्नं तत्र पुनः अनुवर्तयामः परन्तु उड्डयते इति क्रियापदं तत् क्रियापदं स्वीकृत्य भवती एकं वाक्यं करोति वा उड्डयते उड्डयते किं किम् उड्डयते पक्षाम् उड्डयते पक्षी पक्षी इति उड्डयते सो पक्षी इति पदमस्ति किल तत्रापि नकारान्तः पुल्लिङ्गः पक्षिन् शब्दः यथा स्वामिन् शब्दः यथा विद्यार्थिन् शब्दः यथा वनमालिन् शब्दः नकारान्तः पुल्लिङ्गः पक्षी पक्षिणौ पक्षिणः इति भवति पक्षी पक्षिणौ पक्षिणः किमर्थं पक्षी पक्षद्वयम् अस्ति इति कृत्वा पक्षी एवं पक्षी इति वदामः पक्ष ततः एव आगतं भारतीय जनता पक्ष जनतादल पक्ष पक्ष इति शुक्लपक्ष कृष्णपक्ष तदपि भागः इति अर्थः अस्तु वा तस्मिन् अर्थे भवति पक्ष इति पक्षी इति वदामः इतोपि एकं पदमस्ति तत्र पक्षी इति एकं पदं तथैव समानार्थकं पदं किम् अस्ति सरयु भवती स्मरति वा खगः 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 इत्युक्ते खम् इति खे गच्छति इति खगः खम् इति आकाशः आकाशे गच्छति खे खम् खे खे इत्युक्ते यथा रामः रामे वाहनं वाहने तथा खे खम् खे खे गच्छति इति खगः एकरीत्या सूर्यः अपि खगः किमर्थं सः अपि पक्षी इव आकाशे गच्छति खगाय नमः इति तत्र सूर्यनमस्कारमन्त्रः अस्ति मित्राय नमः रवये नमः तथा खगाय नमः इति सूर्यस्य नाम खगः इति सः खगः उत्तमं खगः अथवा पक्षी उड्डयते उत्तमं किम् अन्यत् किम् उड्डयते विमानः विमानं विमानम् उड्डयते सम्यक् उत्तमम् अस्तु इदानीं गरुडवाहन गरुडः उड्डयते गरुडः विष्णुं स्वीकृत्य
उड्डयते। सरयो इदानीं पुनः आञ्जनेयस्य कथा। इदानीं किं जातम्? अञ्जनायाः पुत्रः आञ्जनेयः, सः आञ्जनेयः यदा बालः आसीत् तदा सूर्यं ग्रहीतुं सूर्यं फलम् इति मत्वा चिन्तयति, मन्यते इति मत्वा सः सूर्यं प्रति उड्डयते। अस्तु, अनन्तरं किम्? इदानीं तु सा कथा समापनीया। का कथा? आञ्जनेयः इदानीं सूर्यं ग्रहीतुं गतवान्, इतोपि तत् समाप्ता नास्ति। सूर्यः किं करोति? इन्द्रः सूर्यं रक्षितवान्। रक्षितुं आञ्जनेयस्य कपोले ताडयति। तेन आञ्जनेयस्य मुखं किं भवति? इति भवति। अस्तु, किं वत्स? सूर्यस्य रक्षितुं सूर्यं रक्षितुं इन्द्रः आञ्जनेयं ताडयति। अस्तु, ताडयति। अस्तु, वज्रायुधे ताडयति। वज्रायुधेन ताडयति, हस्तेन ताडयति। वज्रायुधेन ताडयति। दण्डेन ताडयति। गदया ताडयति। आञ्जनेयस्य कपोलः, how do you say? तद् तत्र किं भवति? तत्र ऊदु इति अर्थः। प्रफुल्लितं भवति। अस्तु, प्रफुल्लितं न, प्रायः अन्यत् किमपि पदं स्यात्, अहं वदामि। सुशीले पदं वदतु, वाक्यं वदतु। अञ्जनानन्दनः वीरपुत्रः। अञ्जनायाः पुत्रः वीरः। अस्तु, श्रीहर्ष। आञ्जनेयः अन्यतनामः हनुमान्, मारुति, पवनपुत्रः इत्यादिभिः अनेकनामाभिः। आञ्जनेयः, पवनपुत्रः, अन्यत् किम् उक्तवान्? हनुमान् इत्यादिभिः नामभिः ख्यातः अस्ति। अस्तु, रम्या। आञ्जनेय रामस्य तथापि आञ्जनेयस्य मेलनं किष्किन्धे भवति। सो किष्किन्धा इति आकारान्त स्त्रीलिङ्गशब्दः। किष्किन्धायां रामेण सह मिलति। किष्किन्धायाम्। अस्तु, तत्र पुनः सरयु। इದ ಶೇಖರ, ಶೇಖರ ಆನ್ ಮಾಡ್ಕೊಳ್ಳೋ, ಕ್ಲಾಸಿಗೆ ಬರ್ತೀಯೋ ಏನ್ ಮಾಡ್ತೇನೆ ನೀನು? ಶೇಖರ, ಅಷ್ಟು ಸರಿಯು. ಸುಮ್ನೆ ವೈಫೈ ವೇಸ್ಟ್. हनुमन्तः चिरञ्जीविः। हनुमन्तः इति न भवति।
कन्नडभाषायां हनुमन्त इति वदामः, परन्तु संस्कृतभाषया किं भवति तत्रापि नकारान्तः क्षम्यतां तकारान्तः पुल्लिङ्गः हनुमत् शब्दः, तत्र किं भवति हनुमत् इति शब्दः, हनुमान् इति प्रथमाविभक्तौ भवति, हनुमान् हनुमन्तौ हनुमन्तः इति। हनुमन्तः इत्युक्ते अनेके हनुमन्ताः, तत्र एकः इति न भवति, बहुवचने हनुमन्तः इति, बहुवचने एकवचने हनुमान् इति भवति। अस्तु वा? अवगतवती वा सरयू? अहम् उक्तवान् हनुमान् चिरञ्जीविः आसीत्। चिरञ्जीवी, तत्रापि नकारान्तः पुल्लिङ्गः, चिरञ्जीविन् इति, चिरञ्जीवी इति भवति, चिरञ्जीवी। भवती तत्र भवत्याः पितुः एतत् पश्यतु, किं विवाह आह्वानपत्रिकां पश्यतु, तत्र चि इति भवति, चिरञ्जीवी, चिरञ्जीवी, चिरायु न तत्र तु चिरञ्जीवी इत्येव, चिरञ्जीवी, चिरं जीवति इति चिरञ्जीवी। चिरं नाम बहुकालम् इति अर्थः, जीवति इत्युक्ते जीवति, चिरञ्जीवी इति तत्र। अस्तु, पुनः वदतु सरयू। हनुमान् चिरञ्जीवी अस्ति। चिरञ्जीवी अस्ति। तत्र चिरञ्जीविनः 5 जनाः इति वदन्ति, के जानाति वा भवती? हनुमान्, विभीषणः, विभीषणः वा? आम्, अश्वत्थामा, अश्वत्थामा, बलिर्व्यासो, बलिः व्यासः, कृपाचार्य. I think only five people, right? 5 of them. अश्वत्थामा, बलिर्व्यासो, परशुराम. ಅಷ್ಟು. ಸೊ ಕಲ್ತ್ಕೋದನ ಇಂಪಾರ್ಟೆಂಟ್ ಅದು. ಚಿರಂಜೀವಿಗಳು ಯಾರು ಅಂದ್ಬಿಟ್ಟು. ಆಕ್ಚುಲಿ ಚಿರಂಜೀವಿನ ಪದನೇ ಚಿರಂಜೀವಿ, ಬಟ್ ಅದ್ರಲ್ಲೂ ಕೂಡ ಕೆಲಸ ಏನ್ ಮಾಡ್ತಾರೆ, ದೇ ಆಡ್ ಅನದರ್ ಪದ ಕನ್ನಡದಲ್ಲಿ, ನಿತ್ಯ ಚಿರಂಜೀವಿಗಳು ಯಾರು ಅಂತ. ಅದರಲ್ಲೇ ರಿಡಂಡೆಂಟ್. ನಿತ್ಯ ಚಿರಂಜೀವಿಗಳು ಯಾರು. ಸೊ ಅದಕ್ಕೆ ಆಯ್ತು. ಸುಶೀಲಕ್ಕ, ಹನುಮಾನ್ ಚಿರಂಜೀವಿ ಆಸೀತ್ इति उक्तवती. हनुमान् सुग्रीवस्य मन्त्रिः. पुनः मन्त्रिः न, मन्त्री नकारान्तः पुल्लिङ्गः, मन्त्रिन् शब्दः ಇವತ್ತು ಬರೀ ನಕಾರಾಂತನೇ ಬರ್ತಿದೆ. मन्त्रिन्, मन्त्री, मन्त्रिणौ, मन्त्रिणः इति भवति. अस्तु वा? मन्त्री तत्र. तथैव शास्त्री अपि नकारान्तः पुल्लिङ्गः शास्त्रिन् शब्दः, शास्त्री, शास्त्रिणौ, शास्त्रिणः इति. उदाहरणं कृष्णशास्त्री उदाहरणम्. अस्माकं संस्कृतभारत्याः ज्येष्ठः जनः, तत्र तु नकारान्तः पुल्लिङ्गः शास्त्रिन् शब्दः. अस्तु, पुनः वदतु शिवत्स. हनुमान् सुग्रीवस्य मन्त्री आसीत्. मन्त्री. अस्तु, अस्तु, सम्यक्. रम्या. हनुमान् सागरस्य उपरि उड्डयति. हनुमान् सीताम् अन्वेष्टुम् अथवा सीतान्वेषणार्थं सागरम् उल्लङ्घते. सागरमस्ति, सागरस्य उपरि गच्छति इति अर्थः. महोदय, भवान् उड्डयते उल्लङ्घते इति प्रयोगं कृतवान्.
किमर्थम् उड्डयति न उड्डयति न उड्डयते न, किम् तत्र तु आत्मनेपदी क्रियापदम् उड्डयते डयते इति दयते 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 यथा उड्डयते वर्तते वर्धते शोभते राजते तथा वन्दे याचते तथा क्रियापदानि वन्दे वन्दते सत्यं वन्दते आत्मनेपदी आत्मनेपदी क्रियापदानि अस्तु वा हा इदानीं किं जातं हनुमान् तत्र लङ्कां गतवान् हर्ष कपीशः अक्षयकुमारं हन्तारः एकक्षणं शिला भवत्याः क्रमः ओ भवत्याः क्रमः वा अस्तु क्षम्यतां वदतु कपीशः अक्षयकुमारः हन्तारः अक्षय कुमार इति रावणस्य पुत्रः तं मारयति वा मारयति हन्तारः कपीशः हनुमान् रावणस्य द्वितीयं पुत्रम् अक्षयकुमारं मारयति द्वितीयं पुत्रम् अक्षयकुमारं मारयति हर्ष ಈಗ ಲಂಕಕ್ಕೆ ಹೋಗಿರುತ್ತಲ್ವಾ ನೆಕ್ಸ್ಟ್ ಲಂಕಾ ಆಯ್ತು ಅಲ್ಲ ಅದು ಅಶೋಕವನಂ ಅವರಿಬ್ರದ್ದು ಯುದ್ಧ ಆಗುತ್ತೆ ಅಕ್ಷಯ್ ಕುಮಾರ ಆಮೇಲೆ ಹನುಮಾನ್ ಆಗೋಯ್ತು ಈಗ ಅಕ್ಷಯ್ ಕುಮಾರ್ ಹೊಟ್ಟು ಹೋಗ್ಬಿಟ್ಟು ಆಗ್ಲೇ ಅವನ್ನ ಅರೆಸ್ಟ್ ಮಾಡಿ ಕರ್ಕೊಂಡ್ ಬರೋದು ಹೇಳು ಏನ್ ಹೇಳ್ಬೇಕು ಕ್ಯಾಪ್ಚರ್ ಮಾಡ್ತಾರಲ್ಲ ಬಾಲ ಸುಟ್ಟಿ ಲಂಕಾ ಸುಟ್ಬಿಟ್ಟು ಬರ್ತಾನಲ್ಲ ಅದನ್ನ ಹೆಂಗೆ ಹೇಳೋದು ಏನ್ ಬೇಕೋ ಅದ್ ಹೇಳಿ ಹನುಮಂತ ಲಂಕಾನ ಸುಟ್ಬಿಟ್ಟು ಮತ್ತೆ ವಾಪಸ್ ಬರ್ತಾನೆ ಕಿಷ್ಕಿಂಧೆಗೆ ವಾಪಸ್ ಬರ್ತಾನೆ ಅದನ್ನ ಹೇಳ್ಬೇಕು ನಾನೀಗ ಅಲ್ಲ ಇಂದ್ರಜಿತ್ ಹನುಮಂತನ್ ಹಿಡಿತಾನೆ ಅಂತ ಹೇಳ ಸಾಕು किमपि वदतु शीघ्रम् इंद्रजितः हनुमान् बन्दीं कृतवान् हनुमत तत्र किमस्ति पुनः इन्द्रजित् यथा मरुत् तकारान्तः पुल्लिङ्गः इन्द्रजित् शब्दः इन्द्रजित् इन्द्रजितौ इन्द्रजितः इति प्रथमा विभक्तौ इन्द्रजित् हनुमन्तं तत्र बन्धते हनुमन्तं बन्धते इंद्रजित् हनुमंत बंधते हनुमन्तं बंधते बन्धते सम्यक् उत्तमम् सरयो पुट्टुकरी मरी ಎಲ್ಲಿ ಹೋತು ಓಕೆ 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 ಹಾ 10 ನಿಮಿಷನಾ ಬಯೋ ಬ್ರೇಕ್ 2 minutes 1 minute अस्तु अस्तु जलं भवतु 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 वत्स तदनन्तरं रावणस्य आस्थाने नीतवन्तः हनुमन्तं नीतवन्तः अस्तु हनुमन्तं नीतवन्तः अस्तु बन्धितं हनुमन्तं राक्षसाः रावणस्य आस्थानं नयन्ति आस्थानं प्रयत्ने नयन्ति अस्तु सम्यक् सुशीला सुशीला आಯ್ತಲ್ವಾ ಇಲ್ಲ हनुमन्तः
वीरपुत्रः तदा कारणे रावणस्य लङ्काभयम् उद्भूतवान्। हाँ, सो हाँ, हनुमान वीरः सः रावणे लंकायां च भयम् उत्पादितवान् रावणे इन रावण ರಾವಣನ್ನ ಭಯ ಬಂತು ಅಂತ ರಾವಣೆ ಲಂಕಾಯಾಂ ಚ ಕೇವಲಂ ರಾವಣನಲ್ಲಿ ಮಾತ್ರ ಅಷ್ಟೇ ಅಲ್ಲ ಲಂಕೆಯಲ್ಲೂ ಕೂಡ ಭಯವನ್ನ ಹುಟ್ಟಿಸಿದ ಅಸ್ತು ಉತ್ಪಾದಿತವಾನ್ ಸಮ್ಯಕ್ ರಮ್ಯಾ रामस्य मुद्रिका हनुमन्तः सीतां ददाति सीतां ददाति पुनः वदतु रामस्य मुद्रिका हनुमन्तः रामस्य मुद्रिका सीतां ददाति। हाँ पुनः तत्र हनुमन्तः इति न भवति किमर्थं हनुमन्तः इति बहुवचने भवति हनुमान् इति हनुमान् श्रीरामस्य मुद्रिकां सम्यक् अनन्तरं सीतायै ददाति चतुर्थी यदा यदा ददाति इति क्रियापदं भवति तत्र चतुर्थी यः दानं प्राप्नोति तत् सूचकं पदं चतुर्थी विभक्तौ भवति अत्र सीता प्राप्नोति इत्युक्ते हनुमान् सीता अस्ति तस्यै तत्र सीता इति यत् पदं भवति दानं यः प्राप्नोति जनः सीता अत्र तत् सूचकं पदं चतुर्थी विभक्तौ भवतु इति अस्ति नियमः सीतायै इति हनुमान् रामस्य मुद्रिकां सीतायै ददाति सीतां ददाति इति वदामः सीतां करोति ददाति इति भवति सीतायै ददाति इति वक्तव्यम् अस्तु सम्यक् श्रीहर्ष अन्तिमं वाक्यं ಹನುಮಾನ್ ಅದೇ ಲಂಕಾಯಿಂದ ಬಂದ್ಮೇಲೆ ಹನುಮಾನ್ ರಾಮಾಯ ಸೀತಾ ವಿಷಯೇ ಕಥಯುತಃ ಕಥಯತಿ ಅಥವಾ ಕಥಿತವಾನ್ ಭೂತಕಾले कथयति वर्तमाने चिंता नास्ति पुनः वदतु हनुमान् रामया सीता विषये कथितवान् रामाय रामं कथितवान् इति रामं हनुमान् सीतायाः विषये कथयति अथवा कथितवान् सम्यक् तर्हि वयम् अग्रे सरामः one question पक्षिन् इति नकारान्त पुल्लिङ्ग शब्दः मन्त्रिन् शास्त्रिन् इति अपि नकारान्त पुल्लिङ्ग शब्दः परन्तु बहुवचने they get modified right न पश्यतु शृणोतु पक्षी पक्षिणौ पक्षिणः मन्त्रिणौ मन्त्रिणः शास्त्री शास्त्रिणौ शास्त्रिणः समानम् वनमाली वनमालिनौ वनमालिनः स्वामी स्वामिनौ स्वामिनः विद्यार्थी विद्यार्थिनौ विद्यार्थिनः धनार्थी धनार्थी धनार्थिनौ धनार्थिनः सुखार्थी सुखार्थी सुखार्थिनौ सुखार्थिनः तथा हनुमान् इति हनुमान् तद् भिन्नं तद् नकारान्त नास्ति तकारान्तः तकारान्त हनुमत् शब्दः हनुमत् हनुमत् मरुत् इन्द्रजित् तकारान्त भवत् अपि भवत् भवान् भवन्तौ भवन्तः
हनुमान् हनुमन्तौ हनुमन्तः परन्तु मरुत् किञ्चित् भिन्नं मरुत् मरुतौ मरुतः इति भवति मरुतः मरुतः तत्र मरुतः इति भवन्तः वदन्ति तत्र तु पुल्लिङ्गं बहुवचनं भवति हे मरुतः न मरुतः न मरुत् तथैव वक्तव्यं मरुत् हे मरुत् यदा वयम् अत्र तस्य नाम किं भवति इति चिन्तयन्तः आस्म तदा अहं चिन्तितवान् यदा सामान्यतया किं भवति यत्किमपि नाम भवतु तत् नाम सामान्यतया किञ्चित् भिन्नप्रकारेण जनाः वदन्ति अहं चिन्तितवान् यदा ते वदन्ति संस्कृतेन शुद्धं भवेत् तादृशं नाम स मरुत् इति तेन किं भवति तत्र तकारान्तः पुल्लिङ्गः मरुत् शब्दः प्रथमा विभक्तौ मरुत् एव आमेले अनन्तरं सम्बोधने अपि मरुत् एव उदाहरणं हे मरुत् अथवा एषः मरुत् द्वयमपि शुद्धम् अनन्तरं इंग्लिश आल्सो सम्यक् तत्र उदाहरणं गोविन्दः जनाः किं कुर्वन्ति गोविन्द इति वदन्ति उदाहरणं शशाङ्क इति वदन्ति शशाङ्क इति न वदन्ति तत् अद्यत्वे दक्षिणभारते अपि हलन्त एव वदन्ति नामानि अपि अहं चिन्तितवान् तथा मास्तु तेन अशुद्धं भवति संस्कृतम् इति कृत्वा मरुत् इति उक्तवान् तेन सम्बोधने मरुत् हे मरुत् एषः मरुत् प्रथमा विभक्तौ मरुतः इति मरुतः इति तत्र षष्ठी मरुतः पिता अथवा कोऽपि जनः तत्र बहुवचने वक्तुम् इच्छति वदतु न मरुतः इति अस्तु सो अग्रे सरामः तत्र एकः श्लोकः इदानीं तु आञ्जनेयस्य विषये एव आगतः हे श्रीकर अस्ति वा हे भारती फोन ಮಾಡಿ ಕೇಳು ನಿನ್ನ ಮಗ ಸುಮ್ಮನೆ ವೈಫೈ ವೇಸ್ಟ್ ಮಾಡ್ತೀಯ ಅಂದ್ಬಿಟ್ಟು ಹಲೋ ಇದೆಯಾ ಇದೀನಿ ಮತ್ತೆ ಯಾಕೆ ಅಲ್ಲ ಕಣೋ ಸ್ವಲ್ಪ ವಿಡಿಯೋ ಆನ್ ಮಾಡ್ಕೋತೀಯಾ ಮುಂಚೆ ಒಂದು ನಿಮಿಷ ಕರೆಂಟ್ ಇಲ್ಲ ಕರೆಂಟ್ಗೂ ವಿಡಿಯೋಗೂ ಏನು ವ್ಯತ್ಯಾಸ ಕಾಣಿಸಲ್ಲ ಮುಖ ಕಾಣಿಸಲ್ಲ ಮುಖ ಕಾಣಿಸಲ್ಲ ಅಂತ ಆಯ್ತು ಪರವಾಗಿಲ್ಲ ಕಾಣಿಸುತ್ತೆ ಬೆಳಗುಂಬ ಆಯ್ತು ಆಯ್ತು ಬೆಳಗುಂಬದಲ್ಲಿದ್ದಾನೆ ಈಗ ಮತ್ತೆ ಬಾಕಿಯವನ್ನೆಲ್ಲ ಕರೆಯುವಾಗಲೇ ನೋಡೋಣ ಅವರೆಲ್ಲ ಅಲ್ಲಿ ಯಾರೋ ಬಂದಿಯಾರೆ ಮನೆಗೆ ಅದಕ್ಕೆ ಎಲ್ಲಾನು ತೋರ್ಸು ನಾನು ಕಾರಲ್ಲಿದ್ದೀನಿ ಓ ಬೆಳಗುಂಬದಲ್ಲಿದ್ದಾನೆ ಇವನು ಓಕೆ ಓಕೆ ಶೀರ್ಷ ಹೋದ ಇದಾನ ಶೀರ್ಷ ಪಕ್ಕದಲ್ಲಿ ಇಲ್ಲ ಅವನು ಅಲ್ಲಿ ಯಾರೋ ಬಂದಿಯಾರ ಒಬ್ನೇ ಇದೀನಿ ಆಯ್ತು ಅಲ್ಲಿಗೆ ಎಕ್ಸ್ಕ್ಯೂಸ್ ನಿಂಗೆ ಪರವಾಗಿಲ್ಲ ತೊಂದರೆ ಇಲ್ಲ ಹಾಗಾದ್ರೆ ಏನ್ ಹೇಳ್ಕೊಟ್ಟಿದ್ವಿ ನಮೀಗ ಸೊ ಶ್ರೀಕರ ನಾನು ಶ್ಲೋಕ ಹೇಳ್ತೀನಿ ಕೇಳಿಸ್ಕೋ ಆಮೇಲೆ ನೀನು ಅದನ್ನ ಪದಚ್ಛೇದ ಮಾಡುವಂತೆ ಆಯ್ತಾ ಸೊ ನೀನು ಇದು ಏನು ಝೂಮ್ ಕ್ಲಾಸ್ ಝೂಮ್ ಅಲ್ಲಿ ಇದ್ಕೊಂಡು ಇನ್ನ ಫೋನಲ್ಲಿ ಆಡಿಯೋ ರೆಕಾರ್ಡಿಂಗ್ ಮಾಡಕ್ಕಾಗತ್ತಾ ಇಲ್ಲ ಬೇಡ ಬಿಡು ತೊಂದರೆ ಇಲ್ಲ ಸೊ ಶ್ಲೋಕ ಅಸ್ತು ವಾ ಅನಿರ್ವೇದಶ್ರಿಯೋ ಮೂಲಂ ಬರ್ತಾ ಇದ್ದೀರಾ ಎಲ್ಲೋಯ್ತು ಮಗು ಬಯೋ ಬ್ರೇಕ್ ಮಗು ಅನಿರ್ವೇದ ಶ್ರಿಯೋ ಮೂಲಂ ಅನಿರ್ವೇದಃ ಶ್ರಿಯೋ ಮೂಲಂ ಅನಿರ್ವೇದಃ ಶ್ರಿಯೋ ಮೂಲಂ ಅನಿರ್ವೇದೋ ಶ್ರಿಯೋ ಅನಿರ್ವೇದಃ ಅನಿರ್ವೇದೋ ನ ಅನಿರ್ವೇದಃ ಅನಿರ್ವೇದಃ ಶ್ರಿಯೋ ಮೂಲಂ ಶ್ರಿಯೋ ಶ್ರಿಯೋ ಶ್ರೀ ಶ್ರಿಯೋ ಶ್ರಿಯೋ
श्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततम् सर्वार्थेषु प्रवर्तकः सर्वार्थेषु प्रवर्तकः सर्वार्थेषु प्रवर्तकः पुनः वदामि अनिर्वेदश्रियो मूलम् अनिर्वेद परं सुखम् अनिर्वेदो हि सततम् सर्वार्थेषु प्रवर्तकः सर्वार्थेषु प्रवर्तकः लिखितवन्तः वा? अस्तु तर्हि एकवारम् एतत् दर्शयामि भवन्तः तत् पश्यन्तु तदनुगुणं तत्र अत्र किमस्ति इत्युक्ते श्लोकद्वयमस्ति श्लोकद्वये तत्र किं वदामि श्लोकद्वयस्य पूर्वार्धद्वयम् अहम् उक्तवान् अत्र एकरीत्या परन्तु चिन्ता नास्ति तद् कः श्लोकः कः इति वयं पश्यामः वा क्षम्यतां जातं करोति सफलं दोः कर्म करोति कुस्बंता ಬರೀ ಇಲ್ಲ ನೋಡ್ಕೊಂಡು ಬರೀ ಪೆನ್ನಿಲ್ಲಿಂದು ಪರವಾಗಿಲ್ಲ ಕೊಡ್ತೀನಿ ಬೇರೆ ಪೆನ್ वदामि लिखतु अनिर्वेदो हि अनिर्वेदः श्रियो मूलम् ನೀನೇ ಹೇಳ್ಕೊಡ ಬರ್ತೀನಿ ಸರಿ ಗೊತ್ತಾಗಿಲ್ಲ ವೇಟ್ ಮಾಡಿ भवानेव वदतु अनिर्वेदः श्रियो मूलम् अनिर्वेदः परमसुखः अनिर्वेदः परमसुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः ಗೊತ್ತಿಲ್ಲ ನನಗೆ ಇದು ಶ್ರಿಯೋ ಮೂಲम् ಅಂತ अस्तु इदानीम् अत्र दर्शयामि भवन्तः लिखन्तु अत्र तु एक्चुअली श्लोकत्रयं चतुष्टयम् अस्ति अहं केवलं श्लोकद्वयस्य पूर्वार्धमेव अत्र उक्तवान् सो श्लोकः एवं भवति तत्र यत् उक्तवान् तद् भवन्तः लिखितवन्तः सम्यक् लिखितवन्तः इति पश्यन्तु अनिर्वेदः श्रियो मूलम् अनिर्वेदः श्रियो मूलम् अनिर्वेदः परं सुखम् तद् एकः अर्थः तद् 5 इत्युक्ते सुन्दरकाण्डे अनन्तरं तत्र क्षम्यतां 12 सर्गः 12 सर्गः तत्र 10मः श्लोकः सः 5, 12, 10 इति वा भूयस्तत्र विचेष्यामि न यत्र विचयः कृतः इति तत्र द्वितीयार्धः भवति अनन्तरश्लोकः
अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः इति अस्ति। अनन्तरं करोति सफलं जन्तोः कर्म यच्च करोति सः इति तस्य श्लोकस्य अन्यभागः। सः श्लोकः 5:22-11 इति भवति। अस्तु वा? तत्र एवं कुर्मः, 22 कुर्मः तेन। अनन्तरं इतोपि अग्रिमश्लोकः तत्र तस्मादनिर्वेदकरं यत्नं चेष्टेऽहम् उत्तमम् इति सः निर्णयं करोति। अस्तु वा? पुनः एकवारं वदामः। अनिर्वेदश्रियो मूलम् अनिर्वेद परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः इति श्लोकः तत्र। अस्तु वा? तत्र अहं किम् उक्तवान्? श्लोकद्वयं स्वीकृत्य श्लोकद्वयस्य प्रथमभागमेव अहम् उक्तवान् अस्मि। तत्र अनिर्वेदः इति प्रथमं तु पदानि कानि इति वदामः, एकैकं पदम्। अस्तु वा? रम्या, भवती वदतु प्रथम पङ्क्त्यां पदानि कानि? अनिर्वेदः द्वितीयं अहमेव वदामि किल सर्वं? केवलं तत्र अनिर्वेदश्रियो मूलम् अनिर्वेद परं सुखम् अस्ति किल, तत्र पदानि कानि इति वदतु, तावदेव। अनिर्वेदः श्रियः मूलम् अनिर्वेदः परं सुखम्। परं सुखम् षड् पदानि। अस्तु वा? तत्र अनिर्वेदः। शिवत्स भवान् वदतु द्वितीय भागस्य। अनिर्वेदः हि सततं सर्वार्थेषु प्रवर्तकः इति तत्र पञ्चपदानि। अन्यत्र षड् पदानि, अत्र पञ्चपदानि। अस्तु वा? तत्र अनिर्वेदः इत्युक्ते किं? वेदः इत्युक्ते किं? वेदः इत्युक्ते ज्ञानम् इति अर्थः। ज्ञानम् इति वेदः इत्युक्ते तत्र ज्ञानम् इति अर्थः। निर्वेदः इत्युक्ते किम्? अज्ञानम् इति अर्थः। अज्ञानम्। अज्ञानं यदा भवति किं भवति अस्माकं? सरयो भवती वदतु उदाहरणं। भवती इदानीं चिन्तयतु, भवत्याः अन्तिमपरीक्षा प्रवर्तते। परीक्षां गच्छति, तत्र परीक्षापत्रिकां ददाति का शिक्षिका। भवती पश्यति, परन्तु पूर्वं सिद्धता न कृतवती। इत्युक्ते भवत्याः तत्र परीक्षा लेखने सामर्थ्यं नास्ति। तदा किं भवति? अथवा एवं चिन्तयतु, किञ्चित् पठितवती परन्तु न स्मरति तस्मिन् क्षणे, तदा किं भवति? सर्वं लुप्तं भवति। यदा अज्ञानं भवति तदा वयं किम् उत्तमं किम् अनुत्तमं किं करणीयं किं न करणीयं तत्र अस्माकं सर्वदा सन्देहः भवति। तेन कार्यं सम्यक् न कुर्मः, तदेकं। परन्तु इतोपि अस्ति, निर्वेदः इत्युक्ते यत्किमपि कर्तुम् उत्साहः एव नास्ति इति अर्थः। तत्र किमपि कर्तुम् उत्साहः एव न भवति निर्वेदेन। तत्र एक सामान्य अर्थः अज्ञानमिति। अन्यः अर्थः किं भवति? उत्साहरहितः जनः इति भवति। अस्तु वा? तत्र सो वेदः निर्वेदः। अनिर्वेदः इत्युक्ते डबल नेगेटिव। भवती जानाति वा सरयो डबल नेगेटिव इत्युक्ते किम्? You have you in English? No? ಕನ್ನಡದಲ್ಲಿ ಗೊತ್ತಿರ್ಬೇಕಲ್ಲ ಡಬಲ್ ನೆಗೆಟಿವ್. ನಿಮ್ಮಮ್ಮ ನಿಮ್ಮ ಅಜ್ಜಿ ನಿಮ್ಮ ಅಮ್ಮ ಎಲ್ಲ ಹೇಳ್ತಿರ್ತಾರೆ. ಮಾಡಲ್ಲ ಅಂತ ಹೇಳ್ತಿಲ್ಲ. ಡಬಲ್ ನೆಗೆಟಿವ್ ಏನು? ಆಗಲ್ಲ ಆಗಲ್ಲ ಅಂತ ಹೇಳ್ಬಾರ್ದು, ಅಂದ್ರೆ ಆಗ್ಬೇಕು ಅಂತ ಹೇಳ್ಬೇಕು ಅಂತ ಅರ್ಥ.
ಉದಾಹರಣೆಗೆ ನಿಮ್ಮಮ್ಮ ನಿಂಗೆ ಹೇಳ್ತಾರೆ ಹೋಮ್ವರ್ಕ್ ಮಾಡಬೇಕು ಅಂತ ಮಾಡಲ್ಲ ಅಂತ. ಅಮ್ಮನೇ ಹೇಳ್ತಾರೆ ನಿಂಗೆ ಹೋಮ್ವರ್ಕ್ ಮಾಡಲ್ಲ ಅಂತ ಹೇಳ್ಬಾರ್ದು ಅಂತ. ಮಾಡಲ್ಲ. तथा यदि न कर्तुम् इच्छति तदा अहं कुरु इति वदामि, तस्य श्रवणमेव न भवति तस्य। अस्तु। सो तर्हि तत्र किमस्ति अनिर्वेदः, तत्रापि डबल् नेगेटिव् अस्ति। निर् तत्र तु निः इति तत्र किमस्ति नकारात्मकरूपेण भवति। आ इति अस्ति, तत्रापि विरोधः भवति, तेन वेदः इत्येव भवति। निर्वेदः अनिर्वेदः। अनिर्वेदः इत्युक्ते डूइंग थिंग्स, नोइंग थिंग्स तथा अर्थः। निर्वेदः इत्युक्ते नॉट नोइंग थिंग्स, नॉट डूइंग थिंग्स। अनिर्वेदः इत्युक्ते तस्य विरोधः, ऑपोजिट। किम् अनिर्वेदः इति निर्वेदः इति उत्साहः नास्ति। अनिर्वेदः इत्युक्ते तस्य ऑपोजिट, उत्साहः नास्ति इति। डबल नेगेटिव ಅದು ಅದಕ್ಕೆ ಕೇಳಿದ್ರು ವೇದः ನಿರ್ವೇದः अनिर्वेदः वापस वेदः अनिर्वेदः समानः एकरीत्या। निर्वेदः इत्युक्ते भिन्नं तत्र सिंगल नेगेटिव तत्र। सो अनिर्वेदः, अनिर्वेदः कीदृशः? अनिर्वेदः अस्ति श्रियः मूलम्। श्रियः मूलम्। तत्र ईकारान्तः स्त्रीलिङ्गः श्री शब्दः। श्रीः, श्रियौ, श्रियः। अनन्तरं षष्ठी विभक्तौ अपि श्रियः इति भवति। अस्तु वा? तो श्रियः, श्रियः इत्युक्ते सम्पत् यदस्ति तस्य मूलं किम् अस्ति? अनिर्वेदः किल। उदाहरणं जनाः उत्साहेन कार्यं करोति, कार्यं सः सम्यक् करोति, तेन वर्धते, सः धनं प्राप्नोति इत्यादिकं। यदि सः जनः न उत्तिष्ठति, प्रभाते शालां न गच्छति, गृहपाठं न करोति, न पठति सम्यक् रीत्या इत्यादिकं, तेन किं भवति? सः तु अग्रे न गच्छति जीवने। तदेव तत्र अनिर्वेदः भवति। तर्हि तेन तदेव श्रियः मूलम्। श्रियः मूलम्। अनिर्वेदः परं सुखं। तेन वयं सुखं प्राप्नुमः। परं नाम श्रेष्ठम्, अन्तिमं सुखं प्राप्नुमः। अस्तु वा? ಶಿಖರ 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 ಯಾರಿದ್ದಾರೆ ಅಲ್ಲಿ? ದ್ವಾರಕಿ ಮಾವ. ದ್ವಾರಕಿ ಮಾವನಾ? ಅಸ್ತು, ಕೇಳಿಸ್ಕೊಳ್ಳೋ ದ್ವಾರಕಿ ಅಟ್ಲೀಸ್ಟ್. ಇದು ಅದು ಬೇರೆ ಶೆಟ್ಟಿ ಹೇಳಿದ್ದೀರಾ, ಹನುಮಂತನ ಶ್ಲೋಕ ಇದು. ಹನುಮಂತ ಹೇಳಿರೋ ಶ್ಲೋಕ ಕೇಳಿಸ್ಕೊಳ್ಳಿ. ಹನುಮಂತ ಹೇಳ್ತಿರೋ ಶ್ಲೋಕ ಇದು. ಒಳ್ಳೇದಾಗತ್ತೆ ನಿಮ್ಗೆ, ಇನ್ನೂ ಪುಣ್ಯ ಜಾಸ್ತಿ ಬರುತ್ತೆ. ಹನುಮಂತ ಏನ್ ಹೇಳ್ತಾನೆ? अनिर्वेदः श्रियो मूलम्, अनिर्वेदः परं सुखम्। अनिर्वेदः इत्युक्ते उत्साहः इति, कार्यं कर्तुम् उत्साहः। तत्र अनन्तरं एतं श्लोकं कदा वदति सः? सीतां बहुत्र अन्विष्टवान्। कः? आञ्जनेयः लङ्कायां। कुत्रापि सीता न प्राप्ता। सः चिन्तयति, अनन्तरं तस्य कृते बहु एतद् भवति, उत्साहः गच्छति। किमर्थमित्युक्ते सीता न प्राप्ता। So suddenly he becomes very kind of disillusioned, despondent इत्यादिकं। सः एतावत् भवति, प्राणत्यागं कर्तुं सिद्धः सः। तावत् सः मनसि तस्य। किमर्थमित्युक्ते सीतां न प्राप्नोति, तर्हि रामं किं वदामि? रामः यदा शृणोति सीता न प्राप्ता इति, तत्क्षणमेव सः देहत्यागं कुर्यात्। रामः देहत्यागं करोति चेत् लक्ष्मणः करोति, लक्ष्मणः करोति चेत् अन्ये सुग्रीवः इत्यादयः वानराः कुर्वन्ति। एते कृतवन्तः इति श्रुत्वा अयोध्यायां ते अन्ये सर्वे कुर्वन्ति।
सो लैक् सर्वं किं किं भवति इति चिन्तयन् भवति तदा किं करोमि इति तदा एकक्षणं सः अस्तु किमपि न शक्यते इति एवं पश्यति तदा किञ्चित् स्थानं सः पश्यति तदा एतं श्लोकं वदति इत्युक्ते मीन् अशोकवनम् इतोपि न दृष्टवान् सः तदा पुनः कदाचित् वयं चिन्तयामः किल अस्माकं मनः ನಾವೇ ಮನಸ್ಸಲ್ಲಿ ಅನ್ಸ್ಕೊತಾ ಇರ್ತೀವಲ್ಲ ಮಾಡ್ಲೋ ಬೇಡವೋ ಅಯ್ಯೋ ಬೇಡ ಅಂತ ಕೊನೆಗೆ ಏನೋ ಒಂಥರ ತಕ್ಷಣಕ್ಕೆ ಮನಸ್ಸಲ್ಲಿ ಏನೋ ಆಗುತ್ತೆ ಮಾಡ್ಬೇಕು ಅನ್ಸ್ಬಿಟ್ಟು ಏನೇ ಆಗ್ಲಿ ಮಾಡ್ಬಿಡ್ತೀನಿ ತಥಾ ಹನುಮತಃ ಮನಸಿ ಅಪಿ ತದಾ ಆಗಚ್ಚತಿ किमपि करणीयम् इतोपि इति तदा एतं श्लोकं सः वदति तत्र being depressed is not a solution इति सः वदति Final judgment. Final judgment. being depressed is not a solution iti tatra itukte depressed in the sense not thinking about not able to do kind of thing sah vadati tad परिहारः नास्ति मया इतोपि कार्यं करणीयम् इति तदर्थमेव सः वदति भूयः तत्र विचेष्यामि न यत्र विचयः कृतः यत्र विचयः अन्वेषणं न कृतवान् अस्मि तस्मिन् स्थाने अहं गत्वा पश्यामि सः चिन्तयति सर्वं दृष्टवान् अस्मि इति परन्तु सः चिन्तयति प्रायः तथा न प्रायः कुत्रचित् इतोपि किञ्चित् स्थानं स्यात् यत्र अहम् अन्वेषणं न कृतवान् अनन्तरं सः अनिर्वेदः हि सततं सर्वार्थेषु प्रवर्तकः सर्वार्थेषु इत्युक्ते ज्ञानविषये भवतु धनविषये भवतु सन्तोषविषये भवतु यत्किमपि भवतु सर्वत्र अनिर्वेदः एव प्रवर्तकः उदाहरणं वयं कुत्रचित् गच्छामः we need to make friends with somebody then if we just keep quiet will we ever make friends hey ಸರಿಯೋ ನಿನ್ನ ಇವಾಗ ಹೊಸ ಕ್ಲಾಸ್ ಎಷ್ಟನೇ ಕ್ಲಾಸ್ ಒಳಗೆ 5 6 ಈಗ 5th grade ಹೋಗ್ತೀಯಾ ತತ್ರ ನೂತನಾಃ ಆಗಚ್ಚಂತಿ so if you just keep quiet will they become friends with you you have to go and become friends make friends right तदेव अनिर्वेदः इति अर्थः so meaning that तादृश उत्साहः आवश्यकः करोमि इति एवं मनसङ्कल्पः करणीयः इति वदति अस्तु वा अस्तु श्लोकम् उक्त्वा समापयामः अस्तु वा Light from the tunnel. Light into the tunnel. Light in the tunnel. end of the tunnel सत्यं अस्तु तर्हि रम्या भवती श्लोकं वदतु सरयो श्लोकम् अनुवदति अस्तु वा शृणुमः निर्वेदः श्रियो निर्वेदः श्रियो मूलम् अनिर्वेदः श्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः शिवत्स भवान् किं करोतु एकस्मिन् पत्रे एतं श्लोकं लिखतु इत्युक्ते लघुपत्रे इंडेक्स कार्ड इति अत्र अमेरिका देशे वदन्ति न जानामि भारते अपि तथा अस्ति वा इति नो चेत् चिन्ता नास्ति एतादृशं किमपि पत्रं स्वीकृत्य पत्रे लिखतु तत्र सरयू अस्ति किल डेस्क् तस्याः तत्र स्थापयतु अस्तु वा अतः लिखतु तत्र 5 12 10 इति तत्र श्लोकसङ्ख्या 5 10 12 अनन्तरं आञ्जनेयः एवं वदति इति उपरि लिखतु आञ्जनेय हनुमतः हनुमद्वचनम् अथवा आञ्जनेयस्य वचनम् इति उक्त्वा लिखतु श्लोकः अस्तु वा ಅದು ಅವಳು ಗಟ್ ಮಾಡ್ಕೊಳ್ಳಿ ಅದು ತಿಳ್ಕೊಳ್ಳಿ ಅದವಳು ಆಯ್ತಾ ಸೊ ಸರಿಯೋ ನಿಂಗೆ ಯಾವಾಗ ಸ್ವಲ್ಪ ಇದಾಗ್ಬಿಡುತ್ತೆ ನೋಡು ಏನೋ ಮನಸ್ಸಿಗೆ ಸರಿ ಇರಲ್ಲ
ಆ ಟೈಮಲ್ಲೆಲ್ಲ ಈ ಶ್ಲೋಕ ಹೇಳ್ಕೊ ಆಯ್ತಾ. ಸೋಮಾರಿತನ ಇದ್ದಾಗ ಹಾ ಯಾವಾಗ ಬೇಕಾದ್ರೂ ಇವಾಗ ಉದಾಹರಣೆಗೆ ಯಾರೋ ಬೈತಾ ನಿಂಗೆ ನಿಂಗೆ ಬೇಜಾರ್ಬಿಡುತ್ತೆ ತತ್ರ ಅವಾಗಲೂ ಹೇಳ್ಕೋಬಹುದು ಇಲ್ಲ ಇದು. ವೆರಿ ಗುಡ್. ಆಂಜನೇಯ ಹೇಳಿರೋ ಶ್ಲೋಕ ಇದು ರಾಮಾಯಣದಲ್ಲಿ ಆಯ್ತಾ. ಈ ಶ್ಲೋಕದಿಂದನೇ ಅವನು ಏನಾಗ್ತಾನೆ, ಸೀತೆನ ಹುಡುಕ್ತಾನೆ. ಆಮೇಲೆ ಹುಡುಕ್ಕಾಗುತ್ತೆ. ಸೀತಾನ್ವೇಷಣೆ. ಸಕ್ಸಸ್ ಆಗುತ್ತೆ. ಇಟ್ಸ್ ಅ ವೆರಿ ಟರ್ನಿಂಗ್ ಪಾಯಿಂಟ್ ಇದು. ಅವನು ಇದು ತುಂಬಾ ಇದಾಗ್ಬಿಡ್ತಾನೆ, ರಾಮಾಯಣದ ಕುಗ್ಗ್ ಹೋಗಿರ್ತಾನೆ. ಯಾರು? ಆಂಜನೇಯ ಕುಗ್ಗ್ ಹೋಗೋದು. ಅವಾಗ ಇವನು ಆ ಶ್ಲೋಕ ಹೇಳ್ಕೊತಾನೆ. ಹೇಳ್ಕೊಂಡು ದೆನ್ ಹಿ ಗೋಸ್ ಅಬೌಟ್ ಡೂಯಿಂಗ್ ಆಲ್ ದ ಥಿಂಗ್ಸ್ ಹಿ ಡಸ್. ಪುನಃ ಏಕವಾರಂ ವದಾಮಃ ಉಕ್ತ್ವಾ ಸುಶೀಲ ಭವತಿ ವದತು, ಶ್ರೀಹರ್ಷಃ ಅನುವದತು. ಅನಿರ್ವೇದಃ ಶಿಯೋ ಮೂಲಂ ಅನಿರ್ವೇದಃ ಪರಮ ಸುಖಃ. ನೀ ಹೇಳ್ಬೇಕು. ಶ್ರೀಹರ್ಷ ಹೇಳ್ತಾನೆ ಪರಂ ಸುಖಂ. ಪರಂ ಸುಖಂ. ಮತ್ತಿನ್ನು ಹೇಳು. ಆಯ್ತು. ಅನಿರ್ವೇದಃ ಅರ್ಥನೇ. ಅನಿರ್ವೇದಃ ಶಿಯೋ ಮೂಲಂ. ಶ್ರೀಹರ್ಷ ಅನಿರ್ವೇದಃ ಶ್ರೇಯೋ ಮೂಲಂ. ಅನಿರ್ವೇದಃ ಪರಮ ಸುಖಂ. ಪರಮ ಅನಿರ್ವೇದಃ ಪರಮ ಸುಖಂ. ಪರಂ ಸುಖಂ. ಪರಂ ಪರಂ ಸುಖಂ. ಪರಂ ಸುಖಂ. ಅನಿರ್ವೇದೋ ಹಿ ಸತತಂ. ಅನಿರ್ವೇದೋ ಹಿ ಸತತಂ. ಸರ್ವಾರ್ಥೇಷು ಪ್ರವರ್ತಕಃ. ಸರ್ವಾರ್ಥೇಷು ಪ್ರವರ್ತಕಃ. ನೀವು ಕೂಡ ಬೆಳಗ್ಗೆ ಶ್ಲೋಕ ಹೇಳ್ತಿರಲ್ಲ, ದೇವ್ರ ಶ್ಲೋಕ ಇದನ್ನು ಹೇಳ್ಬಿಡಿ. ಒಳ್ಳೇದು. ಹನುಮಂತ ಹೇಳೋ ಶ್ಲೋಕ ಹೇಳೋ ತೊಂದರೆ ಇಲ್ಲ, ಚೆನ್ನಾಗಿರುತ್ತೆ. ಅಸ್ತು ತತ್ರ ವಿರಮಾಮಃ ಮಂಗಲ ಶ್ಲೋಕ ಮುಕ್ತ ಅಸ್ತ್ವಾ. ಅದ್ಯ ಕಥಾ ನಾಭವತ್, ಕ್ಷಮ್ಯತಾಂ. ಅಗ್ರಿಮ ಸಪ್ತಾಹೆ ಕಥಾಂ ವದಾಮಃ ಇತ್ಯುಕ್ತೆ ಪಠಾಮಃ. ಸರ್ವೇ ಭವಂತು ಸುಖಿನಃ, ಸರ್ವೇ ಸಂತು ನಿರಾಮಯಾಃ, ಸರ್ವೇ ಭದ್ರಾಣಿ ಪಶ್ಯಂತು, ಮಾ ಕಶ್ಚಿತ್ ದುಃಖಭಾಗ್ ಭವೇತ್. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಶ್ರೀಕರ, ನಿನಗೆ ನಾನು ವಾಟ್ಸಾಪ್ ಅಲ್ಲಿ ಕಳಿಸ್ತೀನಿ ಈ ಶ್ಲೋಕನ. ನೀನೇ ಮಾಡೋಂತ ನಾಳೆ ಶೆಟ್ಟಿಹಳ್ಳಿಲೇ ಇದೆಯಾ ನೀನು, ಆಯ್ತಾ? ಸೊ ಶೆಟ್ಟಿಹಳ್ಳಿನಲ್ಲಿ ಎಲ್ಲರಿಗೂ ಹೇಳು ಆಂಜನೇಯ ಶ್ಲೋಕ ಹೇಳ್ಬಿಟ್ಟು ಅದರಿಂದ ಉತ್ಸಾಹ ಪಟ್ಕೊಂಡು ಆಮೇಲೆ ಸೀತಾನ್ವೇಷಣೆ ಮಾಡದ ಅಂತ, ಆಯ್ತಾ? ಕೇಳಿಸ್ತಾ? ಕೇಳಿಸ್ತು. ಓಕೆ, ಉತ್ತಮ. ತರ್ಹಿ ವಯಂ ಅತ್ರ ಶ್ಲೋಕ ಫೋಟೋ ಸ್ವೀಕೃತ್ಯ ವಿಡಿಯೋ ಆನ್ ಮಾಡ್ಕೊಳ್ಳೋ ಶ್ರೀಕರ. ಇನ್ನೇನಿದ್ದಾನೆ ಒಬ್ಬನೇನಾ? ಪಕ್ಕದಲ್ಲಿದ್ದಾನಲ್ಲ ಅವನು ಶ್ರೀಕರ. ಶೀರ್ಷನಾ ಅಥವಾ ದ್ವಾರಕೆ? ದ್ವಾರಕೆ ಸ್ವಲ್ಪ ಮುಂದೆ ಬರ, ಚೂರು ಮುಂದೆ ಬರ ದ್ವಾರಕೆ. ಹಾಗೆ ಹಾಗೆ. ಆಮೇಲೆ ಕನ್ನಡಕ ತಕೊಳ್ಳೋ ನೀನು ದ್ವಾರಕೆ. ಇಬ್ರು ಕನ್ನಡಕ ತಕೊಂಬಿಡಿ, ಪರವಾಗಿಲ್ಲ. ಇಬ್ರು ತಕೊಂಬಿಡಿ ಕನ್ನಡಕ. ತಕೊಂಡು ಸ್ವಲ್ಪ ಮುಂದೆ ಬನ್ನಿ, ಚೂರು ಮುಂದೆ ಬನ್ನಿ. ಹಾಗೆ. ಉತ್ತಮಂ, सम्यक्. अहम् एकक्षणम् अत्र किं वदामि, तत्र योजयामि. अत्र एकक्षणम् आगतं वा इति पश्यामि. प्रायः सम्यक् आगतमस्ति. सम्यक् आगतम्. अस्तु, उत्तमम्. तर्हि पुनः मिलामः. शुभरात्रिः. जय हनुमान्. ಜೈ ಹನುಮಾನ್. ಚಿತ್ತಪೌರ್ಣಮಿ ಶ್ರೀನಿಧಿ ಹುಟ್ಟಿದ ದಿವಸ. Actually, so